हरिः ओम्। यस्ते मन्यो इति सप्तर्चस्य सूक्तस्य तापसो मन्युरऋषिः मन्युर्देवता त्रिष्टुप् छन्दः आद्यायाः जगती छन्दः पाठे विनियोगः। ओम् यस्ते मन्यो विधद्वज्रसायकसः ओजः पुष्यति विश्वमानुषक साह्यामदा समार्यन्त्वया युजा सहस्कृतेन सहसा सहस्वता मन्युरिन्द्रो मन्युरेवास देवो मन्युर्होता वरुणो जातवेदाः मन्युं विश ईळते मानुषीर्याः पाहिनो मन्यो तपसा सजोषाः अभीहि मन्यो तव सस्तवीयान् तपसा युजा विजहि शत्रून् अमित्रः वृत्रः दस्युहा च विश्वावसून्याभरा त्वन्नः त्वं हि मन्यो अभिभूत्योजा स्वयम्भूर्भामो अभिमातिषाहः विश्वचर्षणिः सहुरिः पृतनासु धेहि अभागः सन्नपपरेतो अस्मितवक्रत्वातविषस्य प्रचेतः तन्त्वा मन्यो अक्रतुर्जिहीळाहं स्वातनूर्बलदेयायमेहि अयन्ते अस्म्युपमेह्यर्वाङ् प्रतीचीनः सहुरे विश्वधायः मन्यो वज्रिन्नभिमामाववृत्स्वहनावदस्यूँरुतबोध्यापे अभिप्रेहि दक्षिणतो भवा मेधा वृत्राणि जङ्घनावभूरि जुहोमि ते धरुणम् मध्वो अग्रमुभा उपांशु प्रथमा पिबावा त्वया मन्यो इति सप्तर्चस्य सूक्तस्य तापसो मन्युरऋषिः मन्युर्देवता आद्यानाम् तिसॄणाम् त्रिष्टुप् छन्दः अन्त्यानाम् जगती छन्दः पाठे विनियोगः। ओम् त्वया मन्यो सरथमारुजन्तो हर्षमाणासो धृषिता मरुत्वः तिग्मेषव आयुधा संशिशाना अभिप्रयन्तु नरो अग्निरूपाः अग्निरिव मन्यो त्विषितः सहस्वसेनानीर्नः सहुरे हूत एधि हत्वा यशत्रून् विभजस्व वेद ओजो मिमानो विमृधो नुदस्व सहस्व मन्यो अभिमातिमस्मे रुजन् मृणन् प्रमृणन् प्रेहि शत्रून् उग्रन्ते पाजो नन्वारुरुध्रे वशीवशन्नयस एकजत्वम् एको बहूनामसि मन्यवीळितो विशं विशंयुधये संशिशाधि अकृत्तरुक्त्वया युजा वयन्द्युमन्तम् घोषम् विजयाय कृण्महे विजेषकृदिन्द्र इवानवब्रवोऽस्माकम् मन्यो अधिपा भवेह प्रियन्ते नाम सहुरे गृणीमसि विद्मातमुत्संयत आबभूथा आभूत्या सहजा वज्रसायकसहो बिभर्ष्यभिभूत उत्तरम् क्रत्वा नो मन्यो सह मेद्येधिमहाधनस्य पुरुहूत संसृजि संसृष्टम् धनमुभयम् समाकृतमस्मभ्यम् दत्ताम् वरुणश्च मन्युः भियम् दधाना हृदयेषु शत्रवः पराजितासो अपनिलयन्ताम्।